नमस्कारः भगिनी। अद्य अहं मम वीडियो आफ् करोमि यतोहि अहं नगरान्तरे अस्मि। तस्मात् कारणात् सिग्नल् किञ्चित् पाचि एव भवति। अतः वीडियो आफ् करोमि, प्रेसेण्टेशन् आन् करोमि तदेव। अस्तु माधव। एकक्षणं प्रेसेण्टेशन् दृश्यते वा इति कृपया सूचयतु भगिनी। स्क्रीन् दृश्यते वा? आं महोदय, दृश्यते। आरब्धुं शक्यते वा? कृपया महोदय। आम्। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। वयं मन्त्रार्थवर्गस्य चतुर्थमन्त्रं पश्यन्तः स्मः। चतुर्थमन्त्रः अस्ति नमो वाचे इति। मम ध्वनिः महोदय, श्रूयते खलु? हा, आम्, किन्तु भवतः स्क्रीन् फ्लिप् अभवत्। स्लिप् अभवत्। अबः योजनं। एकक्षणं। किञ्चित् न्यूनं कर्तुं शक्यते। इदानीं पुनः स्क्रीन् दृश्यते महोदय। भाष्यमिति हरि ओम् भगिनि। भाष्यमिति स्लैड् अस्ति महोदय। एतद् दृश्यते वा? शान्तिमन्त्र चतुर्थ। शान्तिमन्त्रस्य स्लैड् दृश्यते वा? चतुर्थ, आमां दृश्यते। नमो वाचे इति अयं मन्त्रः अद्य स्वीकर्तुं शक्यते। अद्य तस्य मन्त्रस्य चिन्तनं कुर्मः। तस्य परिचयः आरम्भे तत्र अयं मन्त्रः तैत्तिरीय आरण्यकस्य चतुर्थप्रपाठकस्य भागे अस्ति। शान्तिमन्त्रत्वेन अस्ति। अत्यन्तं विशिष्टः अयं मन्त्रः। प्रपाठकः नाम अध्यायः इति भवति। प्रपाठकं नाम अध्यायः इति भवति। तत्र षट् विशिष्य तत्र नाना सम्प्रदायाः सन्ति प्रपाठकानां विभागे मन्त्राणां। षट् प्रपाठकाः इति वदन्ति। अनन्तरं दशप्रपाठकाः इति तत्र उपनिषदमपि अन्तर्भावयन्ति चेत् षट् प्रश्नाः तैत्तिरीय आरण्यकस्य। अनन्तरं शिक्षावल्ली ब्रह्मानन्दवल्ली भृगुवल्ली महानारायण उपनिषत् इति 6+4 10 दशप्रपाठकव्यवस्था अपि अस्ति। केवलं षट् प्रपाठकाः इत्यपि व्यवस्था अस्ति। तथापि अत्र अस्य तु चिन्ता नास्ति, यतोहि चतुर्थप्रपाठके अयं मन्त्रः पठ्यते शान्तिमन्त्रत्वेन। तत्र चतुर्थस्य प्रथमे अनुवाके शान्तिपाठार्थः मन्त्रः अभिधीयते। स्वाभीष्टानां देवतानां ऋषीणां च नमस्कारमाह इति। तत्र नानाविध देवतानां ऋषीणां च नमस्कारः अस्मिन् मन्त्रभागे क्रियते इति विशेषः। मन्त्रः एवमस्ति। नमो ॐ नमो वाचे याचोदिता याचानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रकृद्भ्यो मन्त्रपतिभ्यो मामामृषयो मन्त्रकृतो मन्त्रपतयः परा दुर्माहमृषीन् मन्त्रकृतो मन्त्रपतीन् परादां वैश्वदेवीं वाचमुद्यासगं शिवामदस्ताञ्जुष्टान् देवेभ्यः शर्म मेद्यौ शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये
तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तरणमुपस्तृण उपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयासम् प्राणापानौ मृत्योर्मापातं प्राणापानौ मामाह असिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु इति मन्त्रः। अन्यमन्त्रापेक्षया किञ्चित् दीर्घः एव एषः मन्त्रः। अत्र नानाभागाः सन्ति। अत्र तस्य मन्दम् अत्र समीचीनाः अर्थाः अर्थविशेषाः अस्मिन् मन्त्रे सन्ति। मन्दं तस्य अर्थम् आस्वादयामः। तत्र भाष्ये एवमस्ति, अनुष्ठेयस्य कर्मणः मन्त्राधीनत्वात् मन्त्राणाञ्च वाग्देवता शरीरस्वरूपत्वात् तस्यै देवतायै प्रथमं नमस्कारः क्रियते इति भाष्यवाक्यम्। अत्र वाक्यं तु स्पष्टमेव। नाम प्रवर्ग्यः नाम यज्ञः अस्ति, यज्ञस्य कश्चन भागः। प्रवर्ग्यभागस्य मन्त्राः चतुर्थप्रपाठके विशेषेण भवन्ति। तस्य तदेव अनुष्ठेयं कर्म। अनुष्ठेयं यत् कर्म अस्ति तद् अनुष्ठातव्यं। तत् कर्म यदस्ति, यथा वयं तत्र प्रथमप्रपाठके तैत्तिरीय आरण्यकस्य आरम्भे वयं दृष्टवन्तः। आरुणकेतुकचयनम् इत्यादि विषये वयं पूर्वं दृष्टवन्तः। एवमेव प्रवर्ग्यः इति कश्चन यज्ञाङ्गभूतः अनुष्ठानविशेषः अस्ति। तस्य विषये एव विषयविस्तारः अस्मिन् भागे चतुर्थप्रपाठके भवति। तादृशम् अनुष्ठेयं कर्म मन्त्राधीनं। नाम सर्वेपि वेदाः हि यज्ञार्थम् अभिप्रवृत्ताः इति वाक्यमस्ति। तर्हि नानाविधयज्ञकर्मानुष्ठानार्थं वेदमन्त्राणां विनियोगः भवति। तर्हि वेदमन्त्राः किमर्थं सन्ति इति चेत् कर्मानुष्ठानाय सन्ति। एतदेव किञ्चित् प्रेरणात्मकम् अस्ति। वयं पूर्वमपि चर्चां कृतवन्तः। मन्त्राः किमर्थम् इति यदा वयं चिन्तयामः, मन्त्राः अस्मान् कर्मसु प्रेरयेयुः इति। मन्त्राणां जपः समीचीनविषयः एकः। मन्त्राणां जपः कर्तुं शक्यते, परन्तु मन्त्रैः प्रेरिताः सन्तः अस्माभिः कर्माणि अनुष्ठेयानि इति एकः विषयः अस्माभिः मन्दं चिन्तयितुं शक्यः। पूर्वमपि मया प्रथमकक्षायाम् उक्तम् इति स्मरामि। मन्त्राः अब्रकडब्र न सन्ति। वयं किञ्चित् वदामः मैजिकल स्पेल् भवति इति, तादृशभावना नास्त्येव। एतद् वाक्यमपि तदेव बोधयति, अनुष्ठेयस्य कर्मणः मन्त्राधीनत्वात्। तर्हि सामान्यार्थः कः? यज्ञाः करणीयाः चेत् मन्त्रप्रयोगपुरस्सरं यज्ञाः करणीयाः। तर्हि यज्ञः मन्त्राधीनः इति एकः विषयः। स च मन्त्रः वाग्रूपः। मन्त्रो नाम कः इति चेत् वाक् समूहः एव। तस्मात् वाग्देवतायै नमस्कारः आदौ क्रियते अस्मिन् शान्तिमन्त्रे इति विचारसरणिः। तत्र मया किम् उच्यते इति चेत् मन्त्रः किमर्थः इति चेत् अनुष्ठानार्थः। जपरूपं वा अनुष्ठानं भवतु, मन्त्रार्थप्रेरिताः युक्तं कर्म वयं कुर्याम इति। तस्मात् सः एकः तत्र किं वदामः, बै प्रोडक्ट् चिन्तनं तदस्ति भवतु। अत्र यथा मया उक्तं, यज्ञाः सन्ति, यज्ञाः मन्त्रैः प्रेर्यन्ते, मन्त्राः तावत् वाग्रूपाः। तस्मात् वाचः नमस्कारः क्रियते इति। अत्र अन्यदपि चिन्तयितुं शक्यते। वेदानां देवता चिन्तनं कथमस्ति इति वयं पश्यामः। नाम अदृष्टशक्तिः एव काचित् देवता इति या भावना अस्ति। नाम सम् इन्द्र वरुण कोऽपि तत्र आकाशात् पतति सः एव देवः इति एका भावना यदस्ति तदपि अस्ति वेदे, तदपि नास्ति। नाम फोर्सेस् आफ् नेचर्, फोर्सेस् दट् गवर्न् द नेचर्, सा देवता वा चेत् अवश्यं सापि देवता। परन्तु देवता तत्त्वं तत्रैव न समाप्तम्। अस्माकं
मनुष्याणामपि काश्चन विशिष्टशक्तयः भवन्ति। इदानीं वाक् अपि तादृशी काचित् शक्तिः। तत्र वाक् तादृशसामर्थ्यम् आदधाति, यथा वयं पूर्वं चिन्तितवन्तः। तत्र जिह्वाग्रे वसते लक्ष्मीः, जिह्वाग्रे मित्रबान्धवाः, बन्धनं चैव जिह्वाग्रे, जिह्वाग्रे मरणं ध्रुवम् इति जिह्वायाः, जिह्वाद्वारा या अभिव्यज्यते वाक्, तस्याः अत्यन्तं वैशिष्ट्यम् अस्ति। सा विशिष्टा काचित् शक्तिः। वाचा प्रेरिताः बहवः। इदानीं विवेकानन्दमहोदयस्य वाचं वयं पुनः पुनः स्मरामः। ब्रदर्स् अण्ड् सिस्टर्स् आफ् अमेरिका इति सः एकं वाक्यम् उक्तवान्। तां वाचम् अधुनापि वदन्तः, तेन वयं प्रेरिताः भवेम। अरैस् अवेक्, स्टाप् नाट् टिल् द गोल् इस् रीच्ड् इति सः यद् उक्तवान् तद् अद्यापि वयं स्मरामः। तस्मात् कारणात् वाक् मनुष्याणां तादृशी काचित् विशिष्टा शक्तिः इति। वेदे वाचः देवतात्वं तत्र परिगणितमस्ति। अतः ओन्ली अनसीन एंटिटीज एव देवताः, दे रिसैड इन हेवन इति नास्ति। तदेव देवता स्वरूपस्य पूर्णं स्वरूप पूर्ण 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 विवेचनं वेदस्य इति नास्ति। मनुष्ये अपि वाक्शक्तिः अस्ति, मेधाशक्तिः अस्ति, श्रद्धा इति काचित् शक्तिः अस्ति। सर्वा अपि तत्र देवतात्वेन परिगण्यते इति एतदपि अस्माभिः अवधातुं शक्यते, एतदपि चिन्तयितुं शक्यते। मन्त्रार्थ चिन्तनपराः वयं सो देवता स्वरूपस्य नाम अधुनातनकालस्य काः देवताः इति चेत् मन्दिरेषु विग्रहरूपेण याः सन्ति ताः एव देवताः इति अधुनातनसरणिः। परन्तु वेदचिन्तनप्रकारः कः इति चेत् याः याः विशिष्टाः शक्तयः सन्ति, नाम आदिदैविक आदिभौतिक आध्यात्मिक प्रपञ्चे आदिदैविक नाम फोर्सेस् ऑफ नेचर, तत्रापि विशिष्टाः शक्तयः भवन्ति, ताः देवताः। नाम वायुः वेगेन वाति, वृष्टिः महता बलेन वर्षति, पर्वतः महान् अस्ति, एवं तादृश आदिदैविकशक्तयः सन्ति, ताः देवतात्वेन प्रख्याप्यन्ते। एवमेव आदिभौतिक मनुष्येष्वपि केचन ऋषयः भवन्ति, पूजनीयाः भवन्ति, मनुष्येष्वेव केचन देवत्वं प्राप्नुवन्ति स्वस्य कर्मणा। अतः आदिभौतिकप्रपञ्चे ते अनन्तरं प्रत्येकं देवतायाः एकैकं वाहनं, सिंहः वा भवतु, अनन्तरं व्याघ्रः वा भवतु, मूषकः वा भवतु, सर्वेष्वपि देवतास्वरूपं पश्यन्ति। एवमेव मनुष्ये अपि काचित् विशिष्टाः शक्तयः, काश्चन विशिष्टाः शक्तयः भवन्ति। ममैव श्रद्धाशक्तिः, मेधाशक्तिः, प्रज्ञाशक्तिः सर्वमपि विशिष्टं। तत्र विशिष्ट विभूतेः अनुभवं प्राप्नुवन्ति, अतः ताः अपि देवताः। तस्मात् कारणात् एषा वैदिकी देवतानां विषये विशालदृष्टिः। केवलं विग्रहाराधनम् इति एकं स्वरूपम्। एवमेव आदिदैविक आदिभौतिक आध्यात्मिक प्रपञ्चे याः विशिष्टाः शक्तयः ताः सर्वाः अपि देवतात्वेन वेदेषु परिगण्यते इति अस्माकं धर्मस्य वैशिष्ट्यं। सर्वत्र अपि दैवीं भावनां पश्यन्ति। एवमेव वाचि अपि यदा दैवीं भावनां पश्यन्ति, अतः वागपि देवतात्वेन प्रशस्यते, तस्याः प्रशंसा क्रियते। तत्रापि वैशिष्ट्यं पश्यन्तु। वाक्चद्विविध, नमो वाचे इत्येव मन्त्रस्य आरम्भः। नमो वाचे, वाचे नमः नाम चतुर्थी विभक्तिः। यथा विष्णवे नमः इति उच्यते, एवमेव वाचे नमः वाक्शब्दः चतुर्थ्याम् अस्ति। वाचे नमः, वाचः वाग्रूपदेवता या अस्ति तस्यै नमः। सापि याचोदिता याचानुदिता इति वाचि अपि द्वैविध्यमस्ति। उदिता वाक्, अनुदिता वाक् इति। काचित् पूर्वम् उदिता व्याहृता, काचित् अनुदिता व्यवहरिष्यमाणा इति वाचः द्वैविध्यं ते वदन्ति। नाम वाक् पूर्वम् उक्ता वाक् तस्यै अपि नमस्कारः। अग्रे उच्यते व्यवहरिष्यमाण भूतकाले नाम भविष्यत्काले, भूतकालस्य या वाक् व्याहृता उक्ता अभिव्यक्ता तस्यै वाचे नमः। अनन्तरं भविष्यत्काले या वाक् तत्र प्रकटतां प्राप्स्यति तस्याः वाचः कृते अपि नमस्कारः इति। अतः अत्रापि वैशिष्ट्यं पश्यन्तु। भूतकालस्य वाक्
भूतकालस्य वाक् कीदृशी इति वयं किञ्चित् वेदः सर्वदापि अस्मान् चिन्तने प्रेरयति। तर्हि भूतकालस्य उदिता वाक्, भूतकालस्य वाक्, उदिता वाक्, व्यवहृता वाक्, तस्याः कृते नमस्कारः इत्यस्य कः अर्थः? भूतकाले एव अस्माकं पूर्वजाः वेदरूपेण, रामायणरूपेण, महाभारतरूपेण, नानाविध शास्त्रग्रन्थरूपेण ते वाचम् उक्तवन्तः। अतः तादृश साहित्यस्वरूपस्य, वाग्रूपस्य, साहित्यस्वरूपस्य नमस्कारः इति एकः अर्थः स्वीकर्तुं शक्यः। एवमेव तत्तु समाजे तादृशं नाम यदस्ति अस्माकं संस्कृतौ तादृशवाचः नमस्कारः इति उदिता वाक् इति मया एव पूर्वम् उदिता वाक्, नाम मम स्तरे वैयक्तिकस्तरे मया एव पूर्वं याः उक्ताः वाचः तस्यै तादृशवाचे नमः इति अपि कश्चन अर्थः। मया पूर्वं बहवः उत्तमविषयाः उक्ताः सन्ति, तादृश बहुभ्यः अहं कदाचित् उत्तमं विषय, मयि दोषाः अपि स्युः, मम वाचि दोषाः अपि स्युः, परन्तु यान् उत्तमान् विषयान् अहं पूर्वम् उक्तवान्, तादृशवाचः याः मन्मुखात् निःसृताः, तादृशां वाचां कृते अपि नमस्कारः। मयि अपि सद्वाक्य कथनस्य सामर्थ्यम् अस्ति इति मया एव व्याहृतानां सद्वाक्यानां नमस्कारम् अहं करोमि इति। किमर्थं कर्तव्यम् इति चेत्, I also have a potential to speak nice, good, clean, useful words इति यदा वयम् अस्माकमेव सामर्थ्यं स्मरामः, वर्तमानकाले भविष्यत्काले अपि तादृशमेव संस्कारं वयम् अग्रे आनेतुं शक्नुमः। यतोहि सर्वमपि संस्काराधारितमेव, अस्माकं मनसि यादृश संस्कारः भवति तादृशी एव अभिव्यक्तिः भवति। अनेन मन्त्रेण मया पूर्वं याः सद्वाचः उक्ताः तासां कृते नमस्कारः इति वयं यदा वदामः, भविष्यत्काले अपि मया तथा वक्तुं शक्यते, अधुनातनकाले अपि मया तथा कर्तुं शक्यते इति एकः अर्थः। पूर्वं यथा उक्तं, पूर्वं महर्षिभिः मुनिभिः साहित्यरूपेण याः उत्तमाः वाचः, भगवद्गीता, भागवतं, रामायणम् इति तादृश उदिताः वाचः, तस्याः कृते नमस्कारः इति उदिता वाक् इति तस्याः नमस्कारं वयं कृतवन्तः। एवम् अनुदिता वाक् तस्यै अपि नमः इति। नाम इतः परं व्यवहारे भविष्यन्ति वाचः भविष्यत्काले। इदानीं वाचि तादृशं सामर्थ्यम् अस्ति। एकेन भूतकाले कदाचित् विवेकानन्दमहोदयः तथा वाचम् उक्तवान् इति कारणेन बहवः प्रेरिताः। एवं शतशः जनाः एकैकं वचनं श्रोतुं श्रवणेन ते प्रेरिताः। तर्हि वाचि तादृश पोटेन्शियल् अस्ति, वाचि तादृशं सामर्थ्यम् अस्ति, येन बहूनां जनानां सन्मार्गे प्रेरयितुं सामर्थ्यम् अस्ति। अतः तादृश पोटेन्शियल् वाचि अस्ति इति कारणेन वाग्रूपदेवता नाम अनुदिता वाक्, अनुदिता वाक् नाम इतः परं या व्यवहृता भविष्यति तस्यां वाचि अपि तादृश बहुजन सन्मार्ग प्रेरकता अस्ति। तस्मात् कारणात् अनुदितवाचः अपि नमस्कारः इति योऽयं मन्त्रद्रष्टा अस्य सः तस्य एतत् करोति, नाम उच्चारणं करोति। तर्हि भूतकालस्य वाचः कृते अपि नमस्कारः, भविष्यत्कालस्य वाचः कृते अपि नमस्कारः। अन्यदपि इदानीं शान्तिमन्त्रस्य अङ्गतया वाचः नमस्कारः क्रियते। यतोहि अस्माकं शान्तिः वा अशान्तिः वा वागाधारिता एव। एकं वाक्यं दोषेण मया उक्तं तेन मम मनसः शान्तिः नष्टा भवति। एकं सद्वाक्यं मया उक्तं तद् मनसः शान्तिं वर्धयति। वाचः मनसश्च अत्यन्तं नैकट्येन सम्बन्धः अस्ति इति वयं जानीमः एव। तस्मात् कारणात् यदि वाक् शान्ता मनः अपि शान्तं, यदि वाचि अशान्तिः अस्ति मनसि अपि तादृशी अशान्तिः भवति। तस्मात्
भूतकालस्य सद्वचनस्य स्मरणं भविष्यत्काले अपि सद्वचनानां व्यवहारः भविष्यति इति विश्वासः तदस्ति चेत् वर्तमानकालस्य वाचः उपरि सत् प्रभावः भवति। तेन वर्तमानिक शान्तिः अस्माभिः लब्धुं शक्यते इत्येवं शान्तिमन्त्राङ्गतया नमो वाचे याचोदिता याचानुदिता तस्यै वाचे नमो नमो इति वाच चोदिता उदिता अनुदिता इति तादृश उभयरूप पृथक् नमस्कारं कृत्वा नमो वाचे इति प्रथमं समग्रवाचः नमस्कारः, अनन्तरम् उदिता वाक् तस्यै पृथक् नमस्कारः, अनुदिता वाक् तस्यै पृथक् नमस्कारः, पुनः नमो वाचे इति पुनः समूहेण तस्य नमस्कारः इति भूयो भूयः वाक् नमस्क्रियते इति विषयः आदौ उच्यते। अतः वाचः अत्यन्तं महत्त्वम् अस्माकं सम्प्रदाये विशिष्य वैदिकसम्प्रदाये अस्ति। अन्यदपि किम् इति चेत् अवर्स् इस् अ ओरल् ट्रेडिशन्, नाम सर्वमपि श्रुतिपरम्परा इति वयं वदामः। नाम केचन तत्र अस्माकं ज्ञानं सर्वं पुस्तके लेखनम् इत्येतत् 1 or 2 मिलेनिया, परन्तु आरम्भतः अस्माकं परम्परा श्रुतिपरम्परा वागाधारितपरम्परा। बहवः वदन्ति, नाम मैक्स् मुल्लर् इत्यादयः अपि वदन्ति सर्वाणि पुस्तकानि नष्टानि चेदपि भारतीयसंस्कृतिः नष्टा न भवति। किमर्थम् इति चेत् इट् इस् अ ओरल् ट्रेडिशन् इति। अतः किं भक्त्यार् खिल्जी इत्यादयः यदा नालन्दा विश्वविद्यालयमेव दग्धवन्तः, अस्माकं पुस्तकाधारितज्ञानं नास्ति, ततः पूर्वं वाचा अस्माकं सम्प्रदायः संरक्षितः अस्ति। सो तस्मात् कारणात् वागेव अस्माकं संस्कृतेः अपि वाहिका अस्ति। तस्मात् अस्माकं भारतीयपरम्परायां ऋषिपरम्परायाम् आर्षपरम्परायां वाचः अत्यन्तं वैशिष्ट्यमस्ति। अतः पुनः पुनः नमस्कारः। नमो वाचे याचोदिता याचानुदिता तस्यै वाचे नमो नमो वाचे नमः इति पुनः पुनः वाग्रूपदेवतायाः तादृशः नमस्कारः अस्ति। मन्त्राणाम् उच्चारणेन मनसः शान्तिः भवति, सद्वाक्यानाम् उच्चारणेन मनसः शान्तिः भवति इत्येवं वाचि मनस्समाधानप्रदान सामर्थ्यं बहु अस्ति इति कृत्वा नाम अयं दीर्घः मन्त्रः चेदपि केवलम् एकमपि वाक्यं वयं चिन्तयामः चेत् तादृशं तत्र अनुसन्धेयत्वम् अस्ति। नाम वी कैन मेडिटेट अपॉन दिस वन सेंटेंस, नमो वाचे याचोदिता याचानुदिता तस्यै वाचे नमो नमो वाचे नमः इति। अतः नित्यजीवने अपि अस्माकं इंटरपर्सनल रिलेशनशिप इति यद् वदामः तत्रापि वाचः अत्यन्तं महत्त्वम्। अस्माकं वृत्तिजीवने इंटरपर्सनल रिलेशनशिप वन सेंटेंस हियर एंड देयर मिसअंडरस्टैंडिंग इत्यादि इत्यादि बहु भवति इति कारणेन स्पीच हैज अ लॉट ऑफ इम्प्लिकेशन्स इन अवर लाइफ। तस्मात् इट इज वर्शिप वर्दी, इट कैन डू कर्तुम अकर्तुम अन्यथा कर्तुम अस्माकं जीवनमेव परिवर्तयितुं वाचः तादृशं सामर्थ्यम् अस्ति इति कृत्वा अतः वाचः नमस्कारः पुनः पुनः तत्र क्रियते। अनन्तरम् अग्रिमः भागः अस्य मन्त्रस्य नमो वाचस्पतये इति। अतः वाचस्पतये यः वाचः पतिः वाचस्पतिरूपेण सेयं वाग्देवता येन वाचस्पतिरूपेण पाल्यते तस्मै वाचस्पतये नमो नमः। तत्र वाग्देवता वाचस्पतिना पाल्यते इति वाचस्पतिः प्रणम्यते। वाचस्पतिः कः इति चेत् तत्र नानाविध तत्र विवरणं दातुं शक्यते। पौराणिकमपि चिन्तनं कर्तुं शक्यते, किञ्चित् आध्यात्मिकं चिन्तनमपि कर्तुं शक्यते। वाग्देवता ब्राह्मी तुभारती भाषा गीर्वाग्वाणी सरस्वती इति अमरकोशे पश्यामः। वाक् सरस्वती इति यदि भाव्यते तर्हि सरस्वत्याः पतिः कः? सः वाचस्पतिः भवति ब्रह्मदेवः। ब्रह्मदेवः कः? सृष्टिकर्ता। तर्हि क्रिएटिविटी इति यदस्ति, नाम वयं क्रिएटिव् भवामः, तादृश क्रिएटिव् इम्पल्स् भवति, तदनन्तरं नूतन शब्दानां सृष्टिं वयं कुर्मः। तर्हि वाक् यदि देवता
तर्हि वाचस्पतिः अपि देवता क्रिएटिविटी इति वक्तुं शक्यते। पौराणिकदृष्ट्या वाक् सरस्वती चेत् वाचस्पतिः ब्रह्मदेवः, तस्मै नमस्कारः। तस्य तात्पर्यं यदि चिन्त्यते तर्हि वाक् नाम एक्स्प्रेस्ड् वर्ड इति चेत् बिहैण्ड् दट् एक्स्प्रेशन् देर् इस् अ थाट्, देर् इस् क्रिएटिविटी। अतः वाचस्पतिः सः ब्रह्मदेवः, तादृश पवर् आफ् क्रिएटिविटी इति, पवर् आफ् थाट्, पवर् आफ् क्रिएटिविटी एव वाचस्पतिः, तस्मै अपि नमस्कारः इति वेदः वदति। अन्यः अपि अत्र अर्थः अस्माभिः वक्तुं शक्यते, तदपि वेदाधारितमेव अस्माभिः चिन्तयितुं शक्यते। तैत्तिरीय उपनिषदि वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः इति तत्र तैत्तिरीय उपनिषदि वाक्पतिः अथवा वाचस्पतिः कः भवति इति चेत् चैतन्यमेव, प्यूर् कान्शियस्नेस्, तदपि वाचस्पतिः इति शब्दस्य नाम वाक् यदि इन्द्रियं, वाक् यदि इन्द्रियं, इन्द्रियस्य वा मनसः वा शरीरस्य वा कस्यापि कार्यकरणं चैतन्येन विना न भवति। तर्हि चैतन्यमेव, प्यूर् कान्शियस्नेस् एव वाक्पतिः वाचस्पतिः इत्यपि तत्र वेदान्तदृशापि अर्थः स्वीकर्तुं शक्यते। एवम् अत एव वदन्ति मन्त्राणां नानास्तरे अर्थः भवितुमर्हति। तर्हि वेदान्तदृष्ट्या वाक्पतिः अथवा वाचस्पतिः इत्युक्ते कः अर्थः? चैतन्यं, कान्शियस्नेस्। सः एव पतिः, यदि कान्शियस्नेस् अस्ति तदा एव कश्चन व्यवहरति। अनकान्शियस् कश्चन पतितः अस्ति, सः वाचा व्यवहरति वा? न शक्नोति। तस्मात् कारणात् चैतन्यं यदस्ति वाचस्पतिः, तस्मै नमस्कारः इति स्पिरिचुअली ओरिएंटेड येषाम् अस्ति चिन्तनं, वेदान्ताधारितं चिन्तनम् अस्ति, सः अर्थः स्वीकर्तुं शक्यते। केषाञ्चन रिलीजियस्ली ओरिएंटेड माइंड अस्ति चेत् सरस्वती नाम काचित् देवता, सरस्वत्याः पतिः, पौराणिकचिन्तनं येषाम् अस्ति, सरस्वती नाम काचित् देवता, तस्याः पतिः ब्रह्मदेवः, तस्मै नमस्कारः इति। पुनः ये स्वशरीर संबद्धतया आध्यात्मिक चिंतनं ये कुर्वन्ति, व्हाट आर माय कैपेबिलिटीज, इन दैट पर्सपेक्टिव यदि चिन्तनीयं, वाक् नाम काचित् मानवस्य शक्तिः, वाचः पृष्ठतः चिन्तनं, तदेव चिन्तनं, सर्जनात्मक चिन्तनं, क्रिएटिव थिंकिंग, सः वाचस्पतिः इत्येवं वाचस्पतये नमः इति यदा उच्यते, एतावन्तः अर्थाः पुनः तस्य, पुनः I am not violating any frameworks in explaining this, and I am not also stretching it beyond or trying to accommodate whatever I want to say. I am not stretching it beyond the, or I am not going even against the commentary. Tasmat karana, that which goes along with the flow of expression, tadeva maya uchyamanam asti. There is no extraneous ideas which are being presented here. So वेदानाम् अर्थत्रयमपि अस्ति इत्येव तत्र अस्माकं सम्प्रदाये अर्थ एवं प्रथा अस्ति। तस्मात् वाचस्पति शब्दस्य एतावन्तः अर्थाः अस्माभिः वक्तुं शक्यते। उदिता वाक्, अनुदिता वाक्, केवला वाक्, वाचस्पतिः, तस्यापि नमस्कारः इति वयं चिन्तयन्तः स्मः। एका वाक् इति एकस्मिन्नेव विषये कियन्ति चिन्तनानि इति भवन्तः एतस्य मननं कर्तुं शक्नुवन्ति, तावत् गभीरतया अत्र। अतः पुनः शान्तिमन्त्राङ्गतया अस्माभिः चिन्तनीयं चेत् यदेव चिन्तनं तदेव वाचं प्रेरयति। अतः अस्माकं चिन्तनं सद्विषयकं भवतु, सात्विकं भवतु। अतः तदर्थं वाचस्पतये नमस्कारः इति शान्तिमन्त्राङ्गतया यदि चिन्तनीयं, सच्चिन्तनं मम मनसि भवतु, तेन सद्वाक् भवति, भूतकाले अभूत् भविष्यत्काले अपि भविष्यति इति। एवं तस्य अनुष्ठानस्य नाम शान्तिमन्त्राङ्गतया शान्तिं कथं ददाति इति चेत् एवं शान्तिं दातुं शक्नोति इति विचारः। अनन्तरं यथा देवता अग्रिमभाष्य तत्र अग्रिममन्त्रस्य अग्रिमः भागः अस्ति या नमो वाचे याचोदिता याचानुदिता तस्यै वाचे नमो, नमो वाचे नमो वाचस्पतये, एतावत् पर्यन्तम् अस्माभिः चिन्तितं। नम ऋषिभ्यो मन्त्रकृद्भ्यो मन्त्रपतिभ्यः इति अयं भागः। नमः ऋषिभ्यः मन्त्रकृद्भ्यः मन्त्रपतिभ्यः इति अयं भागः इदानीम् अस्माभिः, एषः भागः नमः ऋषिभ्यः मन्त्रकृद्भ्यः मन्त्रपतिभ्यः
इति अस्य भागस्य विषये अस्माभिः चिन्तनीयम्। सः तस्यापि भाष्याधारेणैव वयं चिन्तनं कुर्मः। यथा तत्र भाष्ये अस्ति, यथा देवता नमस्कारः तद्वत् ऋषिभ्यः अपि नमस्कारः अस्तु इति। देवतानां नमस्कारः कृतः एतावत् पर्यन्तम् अस्माभिः। नाम उदिता वाक्, अनुदिता वाक्, वाक् वाचस्पतिः इत्येवं चतुर्विध देवतानां नमस्कारः कृतः। केवलं देवता नमस्कारेण अलं वा इति चेत् न, ऋषिभ्यः अपि नमस्कारः अस्माभिः कर्तव्यः इति। अतएव विशेषः देवतानाम् अदृश्यशक्तीनां यथा नमस्कारः क्रियते, दृष्टे जीवने ये ऋषिजीवनं यापयन्ति तेऽपि नमस्कारार्हाः इति। नाम वेदस्य पश्यन्तु, वेदस्य वैशिष्ट्यं ऋषीणां नमस्कारः इति यदा उच्यते, नाम जनाः वदन्ति खलु, ओ वेदे किमस्ति, मन्त्रः अस्ति, मन्त्रः किमर्थः, यागे नानाविध हविषां समर्पणं, केभ्यः समर्पणम्, अदृष्टशक्तीनां आहुत्यर्थं समर्पणं। केवलम् अदृष्टशक्तयः वेदे नमस्क्रियन्ते वा? न, ऋषयः ये अस्माकं पूर्वजाः, ये ज्ञानदातारः, तेऽपि नमस्क्रियन्ते इति। अयमपि वेदस्य वैशिष्ट्यम्, इदमपि वेदस्य वैशिष्ट्यम् अस्माभिः ज्ञातव्यम् अस्ति। तस्मात् ऋषिभ्यः नमस्कारः। सो ये जनाः, नाम एतदपि अस्ति, नाम पूर्वेभ्यः ऋषिभ्यः नूतनैरुत इत्यपि अस्ति। केवलं प्राचीन कश्यप, अत्रि, अगस्त्य, पुलस्त्य इत्यादीनां प्राचीन ऋषीणां नमस्कारः वा? न, अधुनातन, नाम पूर्वेभ्यः ऋषिभ्यः नूतनैः उत इति स्वयं वेदः वदति। प्राचीनाः अपि ऋषयः आसन्, नवीनाः नूतनाः अपि ऋषयः समुद्भवन्ति, तेभ्यः अपि नमस्कारः इति। एतदेव ह्यूमन् पोटेन्शियल् विषये वेदानां महान् विश्वासः। ओ ओन्ली द पास्ट इज बेस्ट, प्रेजेंट एंड फ्यूचर आर डिग्रेडेड इति कदापि चिन्तनं नास्ति। यथा पूर्वेभ्यः ऋषिभ्यः नमस्कारः, नूतनैः, नाम नूतनाः ये भवन्ति तेषां कृतेपि नमस्कारः। सो ह्यूमन्, नाम मनुष्ये देवत्वं, मनुष्ये अनित विशिष्ट सामर्थ्यं यदस्ति, इट इज ऑलवेज रिकग्नाइज्ड। सो वेदाः मनुष्यान् अपि विशिष्ट सामर्थ्य वद्रूपेणैव पश्यन्ति। अतः मनुष्य इट इज नॉट अदर वर्ल्डली इति एतदेव प्रख्यापयति। नम ऋषिभ्यः, तत्र भाष्यमपि तथैव दर्शयति, यथा देवतानां नमस्कारः तद्वद् ऋषिभ्यः अपि नमस्कारः इति कथनेन अदर वर्ल्डली नास्ति, वेरी मच दिस वर्ल्डली। इट रिकग्नाइजेस द ब्रिलियंसेस एंड एक्सलेंसेस ऑफ द वर्ल्ड नौ एंड हियर इति वैशिष्ट्यम् अस्माभिः ज्ञातुं शक्यते। अतः यथा देवतानां नमस्कारः तद्वद् ऋषिभ्यः अपि नमस्कारः अस्तु इति। नाम ऋषिः नाम कः इत्युक्ते तस्य विशेषणद्वयं। नाम ऋषिभ्यो मन्त्रकृद्भ्यः, मन्त्रकृद्भ्यः इत्यस्ति। मन्त्रकृतः ऋषयः, मन्त्रं कुर्वन्ति इति मन्त्रकृतः। पौरुषेये वेदे कर्तारो न सन्ति, तत् अपौरुषेये इति भवेत्, तत्र उट्टङ्कनदोषः। अपौरुषेये वेदे कर्तारः न सन्ति, तथापि कल्पादौ ईश्वरानुग्रहेण मन्त्राणां लब्धारः मन्त्रकृतः उच्यन्ते इति। तर्हि मन्त्रकृत् शब्दस्य व्युत्पत्तिं यदा पश्यामः, मन्त्रं कुर्वन्ति इति मन्त्रकृत् इति अस्ति। मन्त्रस्य निर्माणं कर्तुं शक्यते वा इति चेत् भाष्ये सायणाचार्याः स्पष्टीकुर्वन्ति, अपौरुषेये वेदे कर्तारः न सन्ति, वेदः अपौरुषेयः, तस्मात् वेदः कर्तुं न शक्यः। अस्माकं सांप्रदायिकः विश्वासः कः अस्ति इति चेत्, यदा ऋषयः अत्यन्तं विशिष्ट मानसिक स्थितिं प्राप्नुवन्ति, ऋतंभरादि विशिष्ट प्रज्ञां प्राप्नुवन्ति, तदा स्वयं वेदाः तन्मुखात् प्रवहन्ति इत्येव। ते बुद्धिपूर्वकं वेदानां रचनं न कृतवन्तः, स्वयं तेषां मुखात् वेदः आविर्भवति इति विश्वासः। तस्मात् वेदस्य नाम मनुष्यान् द्वारीकृत्य वेदाः स्वयम् उद्भवन्ति इति, तदेव अपौरुषेयत्वम्। अगेन अपौरुषेयत्वम् इति चेत् आकाशात् पतति इति न अर्थः। मनुष्यस्य मनः यदा
ऋतंभरा प्रज्ञां केवलं सत्यमेव ग्रहीतुं सामर्थ्यं यदा भवति तादृशं सामर्थ्यं मनः प्राप्नोति, योगानुष्ठानेन समाध्यादि अनुष्ठानेन प्राप्नोति, स्वयं तत्र विचाराः स्फुरन्ति, स्वयं विचाराः प्रवहन्ति इति। तादृशाः ये विचाराः प्रवहन्ति तेषामेव मन्त्रत्वम्। अतः इदम् अपौरुषेयत्वं। तथापि अतः मन्त्रकृत् इति चेत् साक्षात् मन्त्रं कोऽपि कर्तुं न शक्नोति, योगं कर्तुं शक्नोति येन कश्चित् मन्त्रद्रष्टा मन्त्रकर्ता अस्मिन् अर्थे। तर्हि योग मन्त्रकृत् इति चेत् योगकृदेव मन्त्रकृत् योगं कृत्वा समाधिस्थितिं प्राप्नोति, तेन स्वयं वेदाः आविर्भवन्ति इति अस्माकं चिन्तनं, ऋषीणां चिन्तनम्। अतः मन्त्रकृत् शब्दस्य सः अर्थः स्वीकर्तव्यः। अन्यदपि अस्ति, युगान्ते अन्तर्हितान् वेदान् सेतिहासान् महर्षयः लेभिरे तपसा पूर्वम् अनुज्ञाता स्वयंभुवा इत्यपि विचारः अस्ति। नाम यस्मिन् कस्मिन् काले मन्त्राणाम् आविष्कारः जातः, तदनन्तरं कथं जातम् इति चेत् तत्र प्रलयः भवति, प्रलयादनन्तरं पुनः नूतन सृष्टिः यदा भवति तत्र ऋषयः भवन्ति, ते पूर्वतनसृष्टौ के मन्त्राः आसन् इति ते तपः कृत्वा तान् मन्त्रान् सम्प्राप्य तन्मन्त्राधारेण अग्रिमां सृष्टिं कुर्वन्ति। अतः उच्यते मन्त्रलब्धारः मन्त्रकर्तारः इति वक्तुं शक्यते। तर्हि मन्त्रकृत् इत्यस्य अर्थद्वयम् अत्र भाष्ये स्पष्टीकृतमस्ति। एकं तावत् स्व अनुष्ठानेन स्वयं ये मन्त्रान् आविष्कुर्वन्ति ते मन्त्रकृतः इति एका ध्वनिः। द्वितीयः स्पष्टः अर्थः कः इति चेत् पूर्वतनप्रलये जाते नूतनसृष्ट्यारम्भे ऋषयः तपः कुर्वन्ति, ऋषयः आविर्भवन्ति, तपः कुर्वन्ति, पूर्वतन सृष्टेः स्मरणं प्राप्नुवन्ति, स्मरणं प्राप्य तदेव मन्त्रस्य लाभः। एवं मन्त्रलाभरूप मन्त्रप्राप्तिरूप कर्म कुर्वन्ति, तस्मात् मन्त्रकृतः इति उच्यते। अतः ते मार्गदर्शनं कुर्वन्ति, ते मन्त्रस्य स्मरणं कृत्वा एवमेवम् आसीत् पूर्वसृष्टिः, अग्रिमसृष्टौ एवं निर्माणं करणीयम् इति ते मन्त्रान् प्राप्नुवन्ति खलु। तस्मादपि ते मन्त्रकर्तारः, एतादृशमन्त्रान् प्राप्नुवन्ति, तादृशं कर्म कुर्वन्ति इति मन्त्रकृत् इत्यपि अर्थः तथापि स्वीकर्तुं शक्यते इति। अतः तादृश ऋषयः ये समग्रसृष्टेः मार्गदर्शनं कुर्वन्ति तेभ्यः ऋषिभ्यः नम ऋषिभ्यो मन्त्रकृद्भ्यः इति। एतादृशेभ्यः ऋषिभ्यः ये मन्त्रं कुर्वन्ति, मन्त्रस्य आविष्कारं वा मन्त्रस्य स्मरणं वा कुर्वन्ति, ते मन्त्रकृतः इत्युच्यन्ते। नमो नम ऋषिभ्यो मन्त्रकृद्भ्यो मन्त्रपतिभ्यः इति। मन्त्रपतयः अपि ऋषयः इति ऋषीणाम् अन्यदपि विशेषणम् उच्यते। मन्त्रपतिशब्दस्य कः अर्थः? मन्त्रस्य पतयः मन्त्रपतयः मन्त्रस्य पालनात् मन्त्रपतिः इति उच्यते। मन्त्रस्य पालनं कथम् इति चेत् संप्रदाय प्रवृत्त्या महर्षयः मन्त्राणां पालनात् मन्त्रपतयः उच्यन्ते। ऋषीणाम् अन्यदपि दायित्वं संप्रदाय प्रवृत्तिः इति एकं कार्यं कुर्वन्ति। न केवलं ऋषयः मन्त्राणाम् आविष्कारं वा मन्त्राणां स्मरणं वा कुर्वन्ति, मन्त्रम् अग्रिमां सन्ततिं प्राप्नुयात् इति ते प्रयत्नरताः भवन्ति। संप्रदायः इत्यस्यैव कः अर्थः? सम्यक् प्रयच्छन्ति, स्वस्य ज्ञानं प्रदानं, संप्रदानं, संप्रदायः तच्छब्द दानशब्देनैव संप्रदाय शब्दोपि आगतः। पूर्वपरम्परायां यदासीत् अग्रिमां सन्ततिं प्रति यदि गच्छति स एव संप्रदायः। संप्रदायस्य प्रवृत्तिः यथा उत्तरोत्तरसन्ततीनां कृते मया आविष्कृतं ज्ञानं प्राप्नुयात् इति व्यवस्था अस्ति, सा एव व्यवस्था संप्रदायः इत्युच्यते। तत् संप्रदायं ते परिपालितवन्तः, तस्मात् ते मन्त्रपतयः, पालनात् पतिः।
मंत्राणां संप्रदायस्य पालनं ते कृतवन्तः तस्मात् ते मंत्रपतयः नाम वयं वदामः 2000 3000 5000 वर्षाणि वेदानां रक्षणं जातम् अधुनापि वयम् उच्चारयन्तः स्मः कथम् उच्चारयन्तः स्मः किञ्चित् तत्र किं मैजिक् रूपेण किमपि न जातम् अस्माकं सर्व ऋषीणाम् अस्माकं तत्र संस्कारे अस्माकं संस्कृतौ संप्रदाय परिरक्षणं तद् महता प्रयत्नेन अत्यन्तं दारिद्र्यं धनं नास्ति चेदपि कथञ्चित् शास्त्रं संरक्षणीयम् इति महता प्रयासेन अध्ययनं कृत्वा अध्यापनं कुर्वन्तः तदेव तपः तेषाम् अग्रिमसन्ततिं प्रति ज्ञानं प्राप्नोतु इति वयं भवन्तः अपि श्रुतवन्तः स्युः नागेशभट्टस्य कथां सः धनं कश्चित् काशीमहाराजः भवतः आर्थिकसाहाय्यम् आवश्यकं वा इति यदा पृच्छति आर्थिकसाहाय्यं नावश्यकम् अस्मिन् वाक्ये कश्चन सन्देहः अस्ति तस्य परिहारं करोतु इति अत्यन्तं व्याकरणपरम्परा वा वेदपरम्परा वा अन्यशास्त्रपरम्परा वा तस्य परिरक्षणार्थं ते दत्तावधानाः पूर्णतया समर्पितजीवनाः आसन् ते मन्त्रपतयः इति उच्यन्ते अतः ऋषयः मन्त्रकृतः ऋषयः मन्त्रपतयः अपि अतः पुनः अपि अत्र सिस्टमेटिकली वयं चिन्तयामः नूतनविषयाणां सृष्टिः अस्माभिः कर्तुं शक्यते तत् परम्परायां तस्य आधानं तद् अग्रिमसन्ततिं प्रति नयनं तत् अत्यन्तं महत्त्वम् आवहति पेरेंटिंग वयं यदा वयं चिन्तयामः पुत्रोत्पत्तिः पुत्र्याः उत्पत्तिः तु भविष्यति परन्तु तस्यां तस्मिन् अपत्ये पुत्रे वा पुत्र्यां वा समीचीन संस्काराणाम् आधानम् अस्ति खलु पालकानां पेरेंट्स् यादृशं कष्टम् अनुभवन्ति तद् वयं जानीमः तर्हि एकस्मिन् पुत्रे वा पुत्र्यां वा सत्संस्काराधानार्थं सत्संप्रदाय प्रवृत्त्यर्थं पेरेंट्स् पालकाः यादृशं कष्टम् अनुभवन्ति वयं जानीमः समग्रस्य वेद साहित्यस्य तदनुष्ठान परम्परायाः तस्य संस्कृतेः च अग्रिमसन्ततिं प्रति प्रदानम् इत्येतदस्ति तद् इतोपि महत्तरं कार्यं खलु तादृशं कार्यं ते इदानीमपि वयं वेदं पठन्तः स्मः शास्त्रं पठन्तः स्मः संस्कृतम् उच्चारयन्तः स्मः तस्य के निदानभूताः इति चेत् ये सम्प्रदायं व्यवस्थापितवन्तः एवं अध्ययनक्रमः भवेत् तत्र गुरुमुखात् उच्चारणम् अनुच्चारणं भवेत् तस्य एवं परीक्षा भवेत् तत्र वेदस्यापि वयं पदपाठः क्रमपाठः जटापाठः घनपाठः इत्यादि विकृतिपाठाः भवन्ति तेषां क्रमेण यदि रक्षणं क्रियते तर्हि समीचीनं भवति तदा वेदस्य अविकृतं रूपं तत् प्राप्तुं शक्यते इति तत्सर्वं what are all the safeguards that are to be put in place so that the tradition continues in an unbroken way तद्विषये अपि एकं रिसर्च एव कर्तुं शक्यते I mean, what were the safeguards, what were the systems, what were the mechanisms that were evolved by the rishis to ensure that the knowledge flowed from one generation to the other, come what may. There may be internal difficulties, external innovations, etc. Evam satyapi. There may be some damage, loss, but still the knowledge continues. So, katham te jnanam, what were the firewalls that were put in? What were the antivirus software that were put in to protect all these traditions? Tataha tad mantra pati shabdena tatha uchyate ataha tadvishe eva mahad adhyanam kartum shakyate. Now one civilization that has survived the onslaught and the human weaknesses from within, and we are still teaching yoga, ayurveda, vedaha, vedanta to the entire world. So the knowledge is live and kicking even now, relevant even now. तादृश ज्ञानं कथं परिरक्षितं काः व्यवस्थाः कल्पिताः इत्यपि अस्माभिः चिन्तयितुं शक्यते एतत् सर्वं मन्त्रपतिशब्देन अस्माभिः तत्र मननं कर्तुं शक्यते केचन यदि अध्ययन आसक्ताः तर्हि एतद् विषये एव प्रोटेक्शन ऑफ नॉलेज एंड पासिंग इट ऑन टू द नेक्स्ट जनरेशन सर्वत्र इदानीं किं कुर्वन्ति एक्सटर्नल रिट्रीवल मेकानिजम मध्ये स्थापयित्वा
that protect kurvanti and so on and so forth. Parantu when there was an era where no external gadgets were there, human minds only were there, tatra katham parampara rakshanam kritavantah, श्रद्धायाः आधानम् अनन्तरम् अनुष्ठाने निष्ठा मन्त्रोच्चारणे तत्र बद्धादरता एतत् सर्वं तत् zeal कथं कृतवन्तः in human minds. So artificial retrieval mechanism भिन्नं, living human systems मध्ये तद् ecosystem of protecting and passing on the knowledge. So I am really wondering, नाम एतत् अस्माभिः अत्यन्तं आश्चर्यकरविषयः अयम्. अतः मन्त्रपतिः इति पदस्य तादृशं वैशिष्ट्यमस्ति. ते यतः एतादृशं कार्यं कृतवन्तः अतः तेभ्यः नमस्कारः. ये मन्त्रस्य मन्त्राणां वा वेदस्य वा एतादृश परम्परायाः च वाग्रूपेण ते संरक्षणं कृतवन्तः ते सर्वेपि ऋषयः. अतः नम ऋषिभ्यो मन्त्रकृद्भ्यः मन्त्रपतिभ्यः इति ऋषीणां मन्त्रकृतां मन्त्रपतीनां च ऋषीणां नमस्कारः इति अस्माभिः अस्मिन् मन्त्रे द्रष्टुं शक्यते. पुनः मां ऋषयो मन्त्रकृतो मन्त्रपतयः परादुः इति मन्त्रभागः. अग्रिम मां ऋषयः मन्त्रकृतः मन्त्रपतयः परादुः माहं ऋषीन् मन्त्रकृतो मन्त्रपतीन् परादाम् इति अग्रिमः मन्त्रभागः. तस्मिन् किम् उच्यते इति चेत् एतादृशाः एते ऋषयः मन्त्रकृतः मन्त्रपतयः ते मां मा परादुः. एतादृशाः ऋषयः मां यजमानं मा परादुः परादुः परादानम् अवज्ञां मा कुर्वन्तु किन्तु अनुगृह्णन्तु इति प्रार्थना. एतादृशाः मन्त्रकृतः मन्त्रपतयः सन्ति ते मम अवज्ञां न कुर्वन्तु, मम तिरस्कारं न कुर्वन्तु, किन्तु माम् अनुगृह्णन्तु इति प्रार्थना. तादृशमेव मन्त्रकृत्वं तादृशमेव मन्त्रपतित्वं ममापि भवतु इति तथा ते ममापि तादृश आर्षम् अनुग्रहं कुर्वन्तु. ऋषीणां यत् कार्यं नूतनमन्त्राणाम् आविष्कारः अनन्तरम् आविष्कृतानां मन्त्राणां सम्प्रदाये व्यवस्थापनम् इति यत् कर्म तादृशं कर्म ममापि भवतु इति अनुगृह्णन्तु. अतः तादृश ऋषयः मयि अपि तादृश सम्प्रदाय प्रवर्तकत्वं सम्प्रदायार्थं यत् कंटेंट ज्ञानं नूतन ज्ञान सृष्टिः सृष्टानां च अग्रिम अनुवर्तनं तादृशं सामर्थ्यं प्रयच्छन्तु. अहमपि तान् महर्षीन् मा परादाम् अवज्ञां न करोमि किन्तु आदरेण भजामि इति. यथा ते मां न तिरस्कुर्वन्तु ते माम् अनुगृह्णन्तु इति प्रार्थना मम परतः अपि अहमपि तेषाम् अवज्ञाम् अनादरं न कुर्याम्, अहमपि तेषाम् आदरं प्रकटयेयम्. तर्हि अस्माकं ऋषीणां विषये अस्माभिः सम्यक् बोधनीयम्. ऋषयः अस्माकं पूजनीयाः इति भावना. So who are the role models we are projecting for our children अथवा for ourselves? Who are the role models इति. इदानीम् उदाहरणार्थम् अत्रिः इति महर्षिः अस्ति. तस्य शब्दस्य व्युत्पत्तिः अत्रि महर्षिः नाम कः इति चेत् अरात्रि महाभारते एकत्र आगच्छति. अरात्रिरत्रेर्या रात्रिः यां नाधीते त्रिरत्र वै अरात्रिरत्रिवित्येव नाम मे विद्धि शोभने इति एका कथा काचिदस्ति महाभारते. तत्र सप्तसु ऋषिषु एकैकः अपि स्वस्य स्वयं परिचयं वदति. तत्र अत्रि महर्षिः स्वस्य परिचयं वदति. एकस्मिन् यक्षः वा यक्षिणी वा भवति तस्य पुरतः स्वपरिचयं वदति. अरात्रिः अत्रेः या रात्रिः यां नाधीते त्रिरद्य वै. नाम यस्मिन् दिने अहं त्रिवारं वा वेद पठनं न करोमि तस्मिन् दिने अहं निद्रामेव न करोमि. तादृशं व्रतं यस्य यः यदि दिवासमये मया प्रातः मध्याह्ने सायंकाले च यदि वेदपारायणं न क्रियते यां न अधीते त्रिरद्य वै
एकस्मिन् दिवासमये त्रिवारं वेदः न पठितः चेत् तत् प्रायश्चित्तरूपेण अहं रात्रौ निद्रां त्यजामि। सो तादृशः अहम् अतः वस्तुतः मम नाम किम् अरात्रिः इत्येव मम वस्तुतः नाम अरात्रिः the one who goes without sleep at night. For what? If he misses 3 times Veda Parayana during the course of the day. Atha my original name is Aratri, but in tradition what happened? Aratri has become Atri. Atri means the one without three. So Atri Rityeva Namame Vidhi Shobhane. So these are all this is Sampradaya Pravritti. So these are all the greatness of the rishis. We have to Nama Aham Rishin Ma Paradam. Let me not disregard the rishis. Let me know the great contribution to the rishis, the dedication of the rishis in protection and perpetuation of the knowledge. Ityapi sankalpam karoti. Oh God, bless me. Iti yatha prichamaha. Vayam oh divinities, give me that shraddha in you. Ityapi prichati. Atha bhakti or kind of the relationship between bhakta and Bhagavan is not one way. Only I can only receive blessings. Itina. I should also show my respect. I should also show my regard. I should also show my reverence to the divinity. So Rishayaha ma paraduhu. Rishin aham ma paradam. Iti ubhayatha. It's a two-way relationship. Tada eva bhaktihi purna bhavati. इति अत्र बहु स्पष्टीकृतम् अस्ति। अतः अत्र अहं मा परादाम् इत्यत्र ये ऋषयः आसन् अरात्रिः अत्रिः इत्यस्य एकस्य अहं विवरणं कृतवान्। एकैकोऽपि ऋषिः सम्प्रदाये स्वस्य त्यागार्थं ज्ञातः अस्ति। विश्वामित्रस्यापि उदाहरणं वयं स्वीकुर्मः। विश्वमेव यस्य मित्रं, यः कोऽपि तस्य साहाय्यं पृच्छति सः करोत्येव। त्रिशङ्कुः आगतवान्, मां सशरीरं स्वर्गं प्रति प्रेषयतु इति त्रिशङ्कुः आगतवान्। तस्य विषये अस्य अत्यन्तं श्रद्धा अभूत्, तस्मात् सः त्रिशङ्कुमपि तत्र प्रेषितवान् इति। ये अनन्तरं शुनश्शेपः आगतवान्, तस्यापि एतम् अनुगृहीतवान् विश्वामित्रः। अतः येषां तत्र कष्टमस्ति तस्य सर्वस्यापि कष्टनिवारणं कृतवान् विश्वामित्रः ऋषिः, वसिष्ठः, एवम् एकैकस्यापि ऋषेः तादृशम् अस्ति। अतः अहं ऋषीन् मा परादाम्, अतः ऋषीणाम् अहम् अवज्ञां तिरस्कारं न कुर्याम् इति। तदर्थं किं करणीयं? ऋषीणां विषये अस्माभिः अधीत्य अवगन्तव्यम्। अत एव ते ऋषयः उन्नतस्तरे स्थापिताः। तादृशाः ऋषयः अस्मान् प्रेरयेयुः, ते ऋषयः अस्मान् अनुगृह्णीयुः, वयं तेषां ऋषीणां विषये अध्ययनं कुर्याम इति अस्माकं प्रार्थना। इतोपि सः मन्त्रः अनुवर्तते। सो अद्य एतावत् वयं दृष्टवन्तः। नमो वाचे या चोदिता या चानुदिता तस्यै वाचे नमो नमः। वाचे नमो वाचस्पतये नमः। नम ऋषिभ्यः मन्त्रकृद्भ्यः मन्त्रपतिभ्यः। मां ऋषयः मन्त्रकृतः मन्त्रपतयः परादुः। माहं ऋषीन् मन्त्रकृतः मन्त्रपतीन् परादाम् इति एतावत्पर्यन्तं वयम् अद्य दृष्टवन्तः। अत्र मन्त्रभागस्य चर्चाभागस्य च नाम चिन्तनस्य समाप्तिं कुर्मः। यः कोऽपि प्रश्नः अस्ति, प्रश्नस्य विषये चिन्तनं कर्तुं शक्नुमः। नमस्ते महोदय। भवतः स्लाइड्स् न दृष्टवान् टुवर्ड्स् दि एण्ड् 5 minutes। ओ महोदय, अहं मम नगरान्तरे अस्मि इति कारणेन मम दूरवाण्या प्रयत्नं कुर्वन् अस्मि। अहं स्लैड्स् अग्रे प्रेषयामि महोदय। धन्यवादः। ड्यू टु द चेञ्ज् इन् द ग्याजेट् समस्या अस्ति, अहं स्लैड्स् अहं प्रेषयामि। अयं मन्त्रः यः मया विवृतः,
अस्य विषये प्रश्नः एव प्रष्टव्यः इति नास्ति, कोऽपि आशयः अस्ति, ओ एवं नूतनम् अथवा एतादृशं चिन्तनं मया अश्रुतपूर्वम् इत्यादि यदस्ति, अथवा एतस्य विषये कः आशयः, तादृश आशयः अपि अभिव्यञ्जयितुं शक्यः। बहवः आशयाः सन्ति, परन्तु महोदय is like drinking from fire hose. ड्रिंकिंग फ्रॉम फायर होस इत्युक्ते किं महोदय? You are giving so much knowledge to assimilate all that. It's अतः सर्वं भाष्यानुगृहीतमेव वदामि, अतः चिन्तयामि तद्वैशिष्ट्यम् अस्माकं परम्परायाः वैशिष्ट्यम् इति वक्तव्यम्। आम् महोदय। कृपया विरन्तुं शक्यते महोदय इति चिन्तयामि। समापयितुं शक्यते वा? अस्तु, तर्हि शान्तिमन्त्रेण नाम समर्पणमन्त्रेण समापयामः। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। सर्वं श्रीकृष्णार्पणमस्तु। धन्यवादः। नमो नमः। नैके धन्यवादः महोदय। धन्यवादः महोदय। नमो नमः। धन्यवादः महोदय। धन्यवादः। धन्यवादः महोदय। धन्यवादः।